ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्याय। अर्जुनवाच ये शास्त्रविधिमुत्सृज्य यन्ते का श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोर्जस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धादेहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति मां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धस्य एव सः। यजन्ते सात्विका देवान्यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ति तामसा जनाः। अशास्त्रविदं घोरं तप्यन्ते तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः महान् चैवान्त शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः। यज्ञस्तपस्तदादानं तेषां भेदमिमं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा ह्यद्या आहारा सात्विकप्रियाः। कट्वं लवणात्युष्ण तीक्ष्णरुक्षविदाहिनः आहाराराधस्येट दुःखशोकामयप्रदाः। यातयामं गतरसं पूतिपर्युषदं चेद उच्चिष्टमिजामेद्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षभिर्यज्ञो विदृष्टो युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकाः। अभिसन्धाय फलं दम्भार्थं विचैवयत युज्यते भरतश्रेष्ठ तयज्ञं विद्धिराजसं विधिहीनमसरट्टान्नं मन्त्रहीनमदक्षिणं श्रद्धावितं यज्ञं तामसपरिचक्यते। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरन्तपोच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयन्तपोच्यते। मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरेतत्येतपो मानसमुच्यते। अश्रद्धया पर्याप्तं तपः त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्ते सात्विकं परिचक्यते। सत्कारमानपूजार्थं तपोदम्भेन चैवयत् क्रियते इदं प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत्पीडया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसमुदार्थं दातव्यम् इति यद्दानं दीयतेनुपकारिणे देशकाले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्युप्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम्। अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अज्ञातं तत्तामसमुदार्थम्। ओं तत्सदिति निर्देश्यो ब्रह्मणस्ति वेदसमुदाः ब्राह्मणास्तेन वेदा च यज्ञाश्च विताः पुरा। तस्मादोमित्युदाहृत्य यज्ञदानतपःक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां। तदित्यनभिसन्धाय फलं यज्ञतपःक्रियाः दानक्रिया च विधा क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च स्यादित्ये तत्प्रयुज्यते। प्रशस्ते कर्मणि तथा सशब्दपादयुज्यते यज्ञे तपसि दाने च श्रेयस्सदिति चोच्यते। कर्म चैव तदर्थीयं सदित्येवाभिधीयते। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असत्युच्यते पार्थ न च प्रीत्यनो यः। ओं तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। हरे नमः हरे नमः हरे नमः।